हरि ओं मा देवस्य तवा सावितुः परसविष्विनोर्बाहुभ्यां पूषणो हस्ताभ्यां वा आददेनार्जशीदमहग्गुं रक्षासङ्ग्रीव अपि कृन्तामि जवोसि जवयास्मद्वेखो जवयारातीर्तिवेत्तव तारिक्षायतवा पृथिव्यैतवा शुन्धन्ताल्लोकाः पितृखदनाः पितृखदनमसि अगरेणेराशवावेश उन्नेतरेणामेतस्य वित्ता दाधितवास्ताशयति देवस्तवा शाविता मधवानक्तोषो विपालाभियस्तवो खादिभ्यः द्यामगरेणास्पृक्ष आन्तरिक्षं मधियेनापराः पृथिवीमुपरेणादिर्गुं हि जाते धामान्युष्मासि गामदिये जतरा गावो भूरिशरेङ्गा आयाशाः अतराः तदुरुगायस्य विषुडोः परमं पदमवभारि भूरि ब्रह्मावानि तवाक्षतरावानि रायस्पोखावानि पर्जोहामि परमदरिग्गं अक्षतरन्दरिग्गं आयुर्दरिग्गं अपरजान्दरिग्गं विषुडोः कर्माणि पश्याता जातो प्रयतानि पुष्पाशे इन्द्रस्य जुज्याः शाखा तद्विषुडोः परमं पादग्गं सदा पश्यन्ति सूरयः दिवि वा चक्षुराततं पारिवीरासि पारितवा दैवीर्भिषोऽभ्यजन्तां पारि मां जजमानग्गं रायो मानुखियाणां दिवः सोनुर्स्ये खाते पृथिव्या लोक आरण्यस्ते पाशो उपावीरस्युपदेवान् दैवीर्भिषाः परागुरुसिजो वह्नितमं देवतवष्टर्पाशो रामा हव्याते श्रवदन्तां रेवती रामधवंबरे यस्पाते धारया पाशोनि रेतस्य तवा देवा हविः पाशेन पराति मुञ्च मेधारेखा मानुखः देवस्य तवा सावितुः परसविष्विनोर्बाहुभ्यां पूषणो हस्ताभ्यां अग्निखोमाभ्याञ्जुष्टन्नियुनज्मि अभ्यस्त्वौ खादिभ्यो न तवा माता मान्यता मानुपितानुभराता सागर्भ्यो नुशाखा सायुध्याः अग्निखोमाभ्यां तवा जुष्टां परोक्षामि अपां पेरुरस्यापो देवी सवदन्तु सवात्तञ्चित्सद्देवा हविः शन्ते पराणो वातेन गच्छता गुंसामङ्ग निजाजतरैः संज्ञापातिराशिखा घरे तेनाक्तौ पाशुस्तरा येथा गुंगरे वाति जजमाने पर्यन्धा आविशा उरोरन्तरिक्षात् सजुर्देवे नब्बातेनास्याः विखत्मना जाजासामश्यातान्नवा भाव बारेखो बारेखेयासि जितने जितना पातिन्धाः स्वाहा देवेभ्यो देवेभ्यः शवाः माहिर्भोर्मा परेदा कुर्नास्ता आताना नर्वा परेः घृतस्या कोल्या उपारे तस्या पथिया अनु देवीरापः शुद्धा वोढवग्गुं सुपारे विष्टा देवे कुसुपारे विष्टा वायं पारिवेष्टारो भूयाश्म वाचन्ते शुन्धा विपराणन्ते शुन्धा मि चक्षुस्ते शुन्धा मिशरोत्तरन्ते शुन्धा मीनाभिन्ते शुन्धा मिमेढरन्ते शुन्धा मि पायुन्ते शुन्धा मि चारितरांस्ते शुन्धा मि मानस्त आप्यायतां वाक्त आप्य यातां प्राणस्त आप्यायतां चक्षुस्त आप्य याता गुंसरोत्तरन्त आप्यायतां जत्ते कुरोरञ्जदास्ति तन्तत आप्य यातान्निष्ट्यायतां तत्ते सुदियातु शामाहोभ्यः ओ खाधेत्तराय सवसवाधीते मयि नग्गुं हिग्गुं सेः रक्षासाम्भागोऽसि निरस्तग्गुं रस्त इदमहग्गुं रक्षो वेतिष्ठ मीदमहग्गुं रक्षो ववाद इदमहग्गुं रक्षो धामन्तमो नयामि घृते
नदिया वा परेथेवि प्रोरुवाथं वायो वेस्तो कान मग्निराजीस्य वेदुषवाहा सवाहा करेते ऊर्धानवश मारुतं गच्छताम् इदमापः परवहतावदियञ्चमलञ्च जता जत्ताभिदुरोहा निरेतं जिच्चशेपे हवीरुणम् आपो मातस्मादेन सह पवमानश्च मुञ्चतु सन्ते मनो मनसा सम्पराणः पराणेन गच्छताम् रेडस्य अग्निष्टवा श्रीणात्तवापस्तव समरीडन्नवातस्यतवादराज्यै पूषणो रग्गुश्च ऊक्माणो व्याधि खत्रायुतान्तवेखः हरितं हरितपावानः पिबत भाषा पावानः पिबतान्तरिक्षस्याः विराशिसवा दिशः परादिशः आदिशो विदिश उद्दिशो दिग्व्याः शवाः ऐन्दरः पराणो अंगे अंगे निधीत्यादैन्दर उदानो अंगे अंगे निधीता देवतवष्टर्भूरिते षड्गुं सवेतुषालक्ष्म यद्वेखोरूपं भवाति देवतराजन्तमवशेषखायु नुतवा माता पितरो मदन्तु समुदरं गच्छ सवाहान्तरिक्षं गच्छ सवाः देवगुं सवितारं गच्छ सवाः पितरा वरुणौ गच्छ सवाः होरात्रे गच्छ सवाः छन्दा पुंसे गच्छ सवाः दिया वा परेथेवे गच्छ सवाः जगनं गच्छ सवाः सोमं गच्छ सवाः दिव्यन्नभो गच्छ सवाः अग्निं वैशव नारं गच्छ सवाः मनो मे हार्दिच्छादिवन्ते धूमो गच्छादु समर्ज्योतिः परेथेवीं वश्मना प्रेणशवाः मापो मौखधेरिहगुं शीर्धाम्नो धाम्नो राजांस्तातो वारुणनो मुञ्च जदाहुरज्ञा इति वारुणेति शाप महेतातो वारुणनो मुञ्च सुमितरिया न आप ओखधयः सन्तु दुर्मितरियास्प्रसमयि सन्तु जोष्मान्दवेष्टिजत् चब्बायन्त विक्माः हाविक्मातिरिमा आपो हाविक्मा आविवाशति हाविक्मान् देवो अधवारो हाविक्मा अस्तोषोर्जः अग्निर्वोपन्नगृहस्य सदसि सादाय मीन्दराग्न्योर्भागधेयस्तावितर वारुणायोर्भागधेयस्तविषवे थान् देवानां भागधेयस्त अमूर्जा उपासूर्जे जावृब्ब सोर्जः शः तानो हिन्नवन्तवद्वारम् हृदेत्तवा मनश्चेत्तवा दिवेत्तवा सोर्जायतवा ऊर्ध्वा मीमामध्वारं दिवि देवे कुहोत्तराजिता सोमवास्तवां परजा उपावारो हव्यशवास्तवां परजा उपावारो हन्तु शरेणोत्तमग्निः समिधा हवं मे शरेण्यवन्तवापोधिकाश्च देवी श्रोतागरावाणो विदुखो नाजिद्रग्गं शरेणोतु देवाः सविता हवं मे श्रवा देवीरापो अपान्नपाद्यो वा ऊर्मिरे हविकिया इन्द्रियावान्वादिन् तमः तन्देवेभ्यो देवतरादत्ताशुधरापेभ्यो जेखाम्भागारेखी राशि सामुदर्शितवाक्षितिया उन्नयामि समापो अद्भिरगमाता समोखाधि भीरोखाधि जामगने पृत्सुमर्त्यामावा बाजे खुजञ्जुनाः सजन्ताश्वतीरिखाः सवाः देवस्यतवा शवितोः परसा विश्विनोर्बाहुव्य भूषणो हस्ताभियाम् आदधेरावासि गाभि रामीमामधवाराङ्करे धेन्दरा यशुखो तमम् उत्तमेन पाविनोर्जशवन्तं मधुमन्तं पायशवन्तं निगराभियास्था देवश्रुतस्तर्पायातम मनो मे तर्पायात वाचं मे तर्पायात पराणं मे तर्पायाता च
चक्षुर्मे तर्पयात सरोत्तरं मे तर्पयात आत्मानं मे तर्पयात पराजां मे तर्पयात पाशून्य मे तर्पयात गड़ा मे तर्पयात गड़ा मे मा इंद्राय तवा वाशुमते रुद्रा वाता इंद्रा यतवादित्या वाता इंद्राय तवा भीमाति गणेश्येन सोमाभृते गणायेतवा राजस्पोख जत्ते सोमादिविजयो त्रिजित् पृथिव्यां जादुरावन्तारिक्षे तेनास्मये जाजमानायो रुराये कृदयादिदात्रे भोचाः श्वातरास्तव्रतरातुरोराधो गोर्ता अमृतस्या पत्नीः तादेवीर्देवतरे मां जदनन्नायातो पाहुताः सोमस्या पिबाता माभिर्मा संव्यक्ता ऊर्जन्दस्त्वाधिखाणे बीड्वीसति बीडायेत मूर्जन्ददाथम् पाप्माहतो न सोमः परागपागुदगधराक्षरवातस्तव दिश आधावन्तो अम्बानिक्परशमरीर्विदम् तवामङ्गपराशग्वं शेखो देवाः शाविष्ठामर्त्यम् न तवादन्यो मघवन्नस्ति मर्दितेन्द्रपरावि मीते वाचः ओ